कार्यं बालैश्च बालाभिर्बाल्याद् विद्याभिप्रापणम् दुराचारः कुसंगश्च त्याज्यानि व्यसनानि च उत्साहादादरात् कुर्यात् स्वाभ्यासं स्थिरचेतसा व्यर्थतां न नयेत् कालं विद्यार्थी व्यर्थकर्मसु बाल्यादेव दृढीकुर्यात् सेवा विनम्रतादिकम् निर्बलतां भयं चापि नैव गच्छेत् कदाचन बाल्यादेव हि सत्सङ्गं कुर्यात् भक्तिं च प्रार्थनां कार्या प्रतिदिनं पूजा पित्रोः पञ्चाङ्गवन्दना विशेषसंयमः पाल्यः कौमार्ये यौवने तथा अयोग्यस्पर्शदृश्याद्यास्त्याज्याः शक्तिविनाशकाः सत्फलोन्नायकं कुर्यादुचितमेव साहसं न कुर्यात् केवलं यद्धि स्वमनोलोकरञ्जकम् नियतोद्यमकर्तव्येनालस्यमाप्नुयात् क्वचित् श्रद्धां प्रीतिं हरौ कुर्यात् पूजां सत्सङ्गमन्वहम्